सहाय विषयः उपसंहारः। आदौ पंडित अभिलाष राजेन्द्रमिश्रस्य परिचयः। बहुमुखी प्रतिभायाः मारकः तिरुवणिकविराज विश्वविराजः उत्तरप्रदेशस्य जौनपुर जनपदस्य जौनपुर नामक ग्रामे 1943 तमे वर्षे जनवरी मासे द्वितीय दिनाङ्के जन्मः। एतेषां पिता पंडित श्री दुर्गाप्रसाद मिश्रवर्यः, माता अविनाश देवी, पत्नी राजश्री एवं पुत्र क्षेमेन्द्र मिश्रा। राष्ट्रपति सम्मानेन विभूषितः। एते संस्कृत, हिंदी, भोजपुरी, आंग्ल भाषासु पाण्डित्यपूर्ण अनेकान् ग्रन्थान् लेखान् च प्रकाशितवन्तः। तत्र महाकाव्य, लघुकाव्य, खण्डकाव्य, गद्यकाव्य, नाटकादि रचनाः विद्यन्ते इति सुप्रसिद्धमेतत् पुरुषः। परन्तु वैदेशिकभाषायाः अवलम्बनं कृत्वा संस्कृतभाषायां गद्यलिखितरचनायाः कृते तस्य पितामहस्य अनुप्रेरणाप्राप्त्या ततश्च प्रारब्धं कृतवान्। हिंदी उर्दू भाषायाः रचितगद्यलिखायाः संस्कृते अनुवादनं स्वतन्त्ररूपेण संस्कृतगद्यलिखारचनायाः काले प्रतिभायाः परिचयः प्राप्यते। अधुना तस्य पितामहः संस्कृतपितामहः जानते जीवनं भावनावता